गणाधिपत नम श्रीमहासरस्वत नम श्री गुरुभ्यो नम हरि ओ भानी से भानी से भंदे भानी दा मयि वितरा मयि वितरा मयि वितरा मयि वितरा दृष्टिं सकरुणां दृष्टिं सकरुणां दृष्टिं सकरुणां दृष्टिं सकरुणां भवानि त्वन्दासे भवानि त्वन्दासे भवानि त्वन्दासे भवा हवानि <Havā> त्वन्दासे मयि वितरा मयि वितरा मयि वितरा मयि वितरा दृष्टिं सकरुणा दृष्टिं सकरुणाम् दृष्टिं सकरुणाम् दृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन्

भवानित्वमिति यः इति तो स्तोतुं वाञ्छन् इति स्तोतुं वाञ्छन् इति स्तोतुं वाञ्छन् इति कथयति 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 भवानित्वमिति भवानित्वमिति यः भवानित्वमिति यः भवानित्वमिति यः तदैव त्वन्तस्मै तदैव त्वन्तस्मै तदैव त्वन्तस्मै तदैव त्वन्तस्मै दिशसि निज दिशासि निज दिशसि निजा दिशसि निज सायुज्यपदवीं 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 तदैव त्वन्तस्मै तदैव तस्मै तदैव तस्मै तदैव तस्मै दिशसि निज

मुकुन्द ब्रह्मेन्द्र स्फोटा माकोटा स्फोटा मा कोटा स्फोटा मा कोटा स्फोटा मा कोटा निराजितपदाम् निराजितपदां नीराजितपदां नीराजितपदां मुकुन्द ब्रह्मेन्द्र मुकुन्द ब्रह्मेन्द्र मुकुन्द ब्रह्मेन्द्रा मुकुन्द ब्रह्मेन्द्रा स्फोटा माकोटा स्फोटा माकोटा स्फोटा माकोटा स्फोटा माकोटा निराजितपदाम् निराजितपदां नीराजितपदां नीराजितपदाम् भवानि त्वन्दासे मयि वितरदृष्टिं सकरुणा भवानि त्वन्दासे मयि वितरदृष्टिं सकरुणां भवानि त्वन्दासे मयि वितरदृष्टिं सकरुणां भवानि त्वन्दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाञ्छन् कथयति भवानित्वमिति यः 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 तदैव स्मै दिशसि निजसायुज्य पदवीं तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्रस्फुट नीराजितपदाम् मुकुन्द ब्रह्मेन्द्रस्फुटमकुटनीराजितपदां मुकुन्द ब्रह्मेन्द्रस्फुटमकुटनीराजितपदां मुकुन्द ब्रह्मेन्द्रस्फुटमकुटनीराजितपदां भवानि त्वं दासेमयि वितरदृष्टिं सकरुणाम् भवानि त्वन्दासे मयि वितरदृष्टिं सकरुणाम् भवानि त्वन्दासे मयि वितरदृष्टिं सकरुणा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् <tale and father authoritylvablo> इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः इति स्तोतुं वाञ्छन् कथयति भवानित्वमिति यः इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः इति स्तोतुं वाञ्छन् कथयति भवानित्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्यपदवीम् तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्रस्फुटमकुटनीराजितपदा स्फुटमकुटनीराजितपदां मुकुन्द ब्रह्मेन्द्रस्फुट मकुटनीराजितपदां मुकुन्द ब्रह्मेन्द्रस्फुटमकुटनीराजितपदां मयि वितरदृष्टिं सकरुणा भवानि त्वन्दासे मयि वितरदृष्टिं सकरुणाम् भवानि त्वं दासे मयि वितरदृष्टिं सकरुणां भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानित्वमिति यः इति स्तोतुं वाञ्छन् कथयति भवानित्वमिति यः इति स्तोतुं वाञ्छन् कथयति भवानित्वमिति यः इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वन्तस्मै दिशसि निजसायुज्यपदवीम् तदैव त्वन्तस्मै दिशसि निजसायुज्यपदवीम् तदैव त्वन्तस्मै दिशसि निजसायुज्यपदवीं तदैव त्वन्तस्मै दिशसि निजसायुज्यपदवीं मुकुन्द ब्रह्मेन्द्र मुकुन्द ब्रह्मेन्द्रस्फुटमकुटनीराजितपदाम् ముకుంద బ్రంహేంద్ర స్ఫుటమకుటనీ పదాం ముకుంద బ్రంహేంద్ర స్ఫుటమకుటనీ పదాం ఉచ్చారణ చూసుకున్నట్టయితే భవానిత్వందాసే భవానిత్వందాసే ని దీర్ఘం లేదు హ్రస్వమే భవానిత్వం భవానీ కాదు ఎందుకు అనంటే మనం మామూలుగా పలానా వాళ్ళ పేరు భవానీ అని చెప్పామనుకోండి అప్పుడు భవానీ దీర్ఘం ఉంటుంది కానీ మనం పిలుస్తున్నాం భవానీ అని సంబోధన చేస్తున్నాం అక్కడ దీర్ఘం ఉండదు ఇక్కడ కవన హ్రస్వమే భవానీ త్వందాసే త్వందాసే దాసే అనకూడదు త్వందాసే మయి వితర దృష్టిం సకరుణాం ఇది స్తోతు వాంఛన్ కథయతి భవానిత్వమితి య హథయతి కథయతి అనకూడదు నాలుగో అక్షరం కాదు రెండవ అక్షరం థ ద ధ ధ అంటే నాలుగో అక్షరం థ అంటే రెండవ అక్షరం కథయతి మామూలుగా కూడా మనం వ్యవహారంలో కథ అన్నప్పుడు కూడా రెండో అక్షరమే వాడాలి నాలుగో అక్షరం వాడకూడదు కథలు అనే అనాలి తప్ప కథలు అనకూడదు వాడుకలో వచ్చేసింది కథయతి భవానిత్వమితి ఇక్కడ కూడా అంతే త్వమితి యహ తదైవ ంతస్మై ఇక్కడ కూడా థంతస్మై దిశసి నిజ సాయుజ్య పదవీం సాయుజ్య జ్య అనంత కానీ సాయుజ్య అనకూడదు జాకింద య జాకింద జ పలకకూడదు నిజ సాయుజ్య పదవీం ముకుంద బ్రహ్మేంద్ర మకుట नीराजितपदां मुकुन्द ब्रह्मेन्द्रस्फुट मकुट नीराजितपदाम् अनि उच्चि स्वस्ति